श्रीदशमहाविद्यास्तोत्रम्। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो। श्रुतं ज्ञानं महादेव नानातन्त्रतवाननात्। इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो। कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणम्। मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षैधायकम्। श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदम्। मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनम्। शमशान साधनं योनि साधनं ब्रह्म साधनं। क्रिया साधनकं भक्ति साधनं मुक्ति साधनं। तव प्रसादात् देवेशे सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्ड विनाशिनी। नमस्ते कालिके काला महाभय विनाशिनी। शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं। जगत्शोभकरीं विद्यां जगत्सृष्टिविधायिनीं। करालां विकटां घोरां मुण्डमाला विभूषितां। हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां। हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरं गणैर्युतां। मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं। उग्रामुग्रमयीमुग्रा तारामुग्रगणैर्युतां। नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां। प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं। आद्यामाद्य गुरोराद्या माद्यनाथ प्रपूजितां। श्रीं दुर्गां धनदामन्ना पूर्णां पद्मां सुरेश्वरीं। प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बाला मबला गणभूषितां। शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं। सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां। नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां। सर्वसिद्धिप्रदां नित्या मनित्यां गुणवर्जितां। सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां। विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं। महेशभक्ता माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं। रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं। भैरवीं भुवनां देवीं लोलज्जिह्वां सुरेश्वरीं। चतुर्भुजां दशभुजा मष्टादशभुजां शुभां। त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम्। अट्टहासामट्टहासा प्रियां धूम्रविनाशिनीं। कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं। षोडशीं विजयां भीमां धूमां च बगलामुखीं। सर्वसिद्धिप्रदां सर्वा विद्यामन्त्रविशोधिनीं। प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं। पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिने।
कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धि स्यात् स्तोत्रपाठाद्दिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डे स्तवपाठाद्भुजङ्गिने काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गे कमलात्मिका एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननात् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षैधायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं शमशान साधनं योनि साधनं ब्रह्म साधनं क्रिया साधनकं भक्ति साधनं मुक्ति साधनं तव प्रसादाद् देवेशे सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्ड विनाशिनी नमस्ते कालिके काला महाभय विनाशिनी शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्रा तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्य गुरोराद्या माद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्ना पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बाला मबला गणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्या मनित्यां गुणवर्जितां सगुणां निर्गुणां धिया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्ता माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां
रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलज्जिह्वां सुरेश्वरीं चतुर्भुजां दशभुजामष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वा विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिने कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धि स्यात् स्तोत्रपाठाद्दिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डे स्तवपाठाद्भुजङ्गिने काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गे कमलात्मिका एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननात् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षैधायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं शमशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्ति साधनं मुक्तिसाधनं तव प्रसादात् देवेशे सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि नमस्ते कालिके काला महाभयविनाशिनि शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्रा तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्य गुरोराद्या माद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्ना पूर्णां पद्मां सुरेश्वरीं
प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बालामबला गणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यामनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्ता माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलज्जिह्वां सुरेश्वरीं चतुर्भुजां दशभुजामष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहासा प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वा विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिने कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धि स्यात् स्तोत्रपाठाद्दिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमीदिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डे स्तवपाठाद्भुजङ्गिने काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गे कमलात्मिका एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननात् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षैधायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं शमशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्ति साधनं मुक्तिसाधनं तव प्रसादात् देवेशे सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी नमस्ते कालिके काला महाभयविनाशिनी शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां
सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्रा तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्य गुरोराद्या माद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्ना पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बाला मबला गणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्यामनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्ता माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलज्जिह्वां सुरेश्वरीं चतुर्भुजां दशभुजा मष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहासा प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वा विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिने कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धि स्यात् स्तोत्रपाठाद्दिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डे स्तवपाठाद्भुजङ्गिने काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गे कमलात्मिका एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननात् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षैधायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं शमशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्ति
साधनं मुक्तिसाधनं तव प्रसादात् देवेशे सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि नमस्ते कालिके काला महाभयविनाशिनि शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्रा तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्य गुरोराद्या माद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्ना पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बाला मबला गणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्या मनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्ता माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलज्जिह्वां सुरेश्वरीं चतुर्भुजां दशभुजा मष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहासा प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वा विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिने कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धि स्यात् स्तोत्रपाठाद्दिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डे स्तवपाठाद्भुजङ्गिने काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गे कमलात्मिका एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। श्रीपार्वत्युवाच
नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननात् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्यात् गुह्यं मोक्षैधायकम् श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं शमशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्ति साधनं मुक्तिसाधनं तव प्रसादात् देवेशे सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी नमस्ते कालिके काला महाभयविनाशिनी शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्रा तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्या माद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्ना पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बाला मबला गणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्या मनित्यां गुणवर्जितां सगुणां निर्गुणां धिया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्ता माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलज्जिह्वां सुरेश्वरीं चतुर्भुजां दशभुजा मष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहासा प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वा विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिने कुजवारे चतुर्दश्या ममायां जीववासरे
शुक्रे निशिगते स्तोत्रम् पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धि स्यात् स्तोत्रपाठाद्दिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रम् मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डे स्तवपाठाद्भुजङ्गिने काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गे कमलात्मिका एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननात् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षैधायकम् श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं शमशान साधनं योनि साधनं ब्रह्म साधनं क्रिया साधनकं भक्ति साधनं मुक्ति साधनं तव प्रसादात् देवेशे सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्ड विनाशिनी नमस्ते कालिके काला महाभय विनाशिनी शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरं गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्रा तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्य गुरोराद्या माद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्ना पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बाला मबला गणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्या मनित्यां गुणवर्जितां सगुणां निर्गुणां धिया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्ता माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं
लोलज्जिह्वां सुरेश्वरीं चतुर्भुजां दशभुजामष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वा विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिने कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धि स्यात् स्तोत्रपाठाद्दिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डे स्तवपाठाद्भुजङ्गिने काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गे कमलात्मिका एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननात् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षैधायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं शमशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्ति साधनं मुक्तिसाधनं तव प्रसादात् देवेशे सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी नमस्ते कालिके काला महाभयविनाशिनी शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीं उग्रामुग्रमयीमुग्रा तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्यगुरोराद्या माद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्ना पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां
त्रिपुरां सुन्दरीं बाला मबला गणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्या मनित्यां गुणवर्जितां सगुणां निर्गुणां धिया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्ता माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलज्जिह्वां सुरेश्वरीं चतुर्भुजां दशभुजामष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहास प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वा विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिने कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धि स्यात् स्तोत्रपाठाद्दिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डे स्तवपाठाद्भुजङ्गिने काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गे कमलात्मिका एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननात् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षैधायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं शमशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्ति साधनं मुक्तिसाधनं तव प्रसादात् देवेशे सर्वाः सिद्ध्यन्ति सिद्धयः ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनी नमस्ते कालिके काला महाभयविनाशिनी शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगच्छोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरं गणैर्युतां
मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्रा तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं विश्वेश्वरीं महाघोरां विकटां घोरनादिनीम् आद्यामाद्यगुरोराद्या माद्यनाथ प्रपूजितां श्रीं दुर्गां धनदामन्ना पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां त्रिपुरां सुन्दरीं बाला मबला गणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्या मनित्यां गुणवर्जितां सगुणां निर्गुणां ध्येया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्ता माहेशीं महाकालप्रपूजितां प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलज्जिह्वां सुरेश्वरीं चतुर्भुजां दशभुजा मष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहासा प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वा विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिने कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात् त्रिपक्षे मन्त्रसिद्धि स्यात् स्तोत्रपाठाद्दिशङ्करे चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात् केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा जागर्ति सततं चण्डे स्तवपाठाद्भुजङ्गिने काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गे कमलात्मिका एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। श्रीपार्वत्युवाच नमस्तुभ्यं महादेव विश्वनाथ जगद्गुरो श्रुतं ज्ञानं महादेव नानातन्त्रतवाननात् इदानीं ज्ञानं महादेव गुह्यस्तोत्रं वद प्रभो कवचं ब्रूहि मे नाथ मन्त्रचैतन्यकारणं मन्त्रसिद्धिकरं गुह्याद् गुह्यं मोक्षैधायकं श्रुत्वा मोक्षमवाप्नोति ज्ञात्वा विद्यां महेश्वर। श्रीशिव उवाच दुर्लभं तारिणी मार्गं दुर्लभं तारिणी पदं मन्त्रार्थं मन्त्रचैतन्यं दुर्लभं शवसाधनं शमशानसाधनं योनि साधनं ब्रह्मसाधनं क्रियासाधनकं भक्ति साधनं मुक्तिसाधनं तव प्रसादाद् देवेशे
सर्वाः सिद्ध्यन्ति सिद्धयः। ॐ नमस्ते चण्डिके चण्डे चण्डमुण्डविनाशिनि। नमस्ते कालिके काला महाभयविनाशिनि। शिवे रक्ष जगद्धात्रे प्रसीद हरवल्लभे। प्रणमामि जगद्धात्रीं जगत्पालनकारिणीं जगत्शोभकरीं विद्यां जगत्सृष्टिविधायिनीं करालां विकटां घोरां मुण्डमाला विभूषितां हरार्चितां हराराध्यां नमामि हरवल्लभां। गौरीं गुरुप्रियां गौरा वर्णालङ्कारभूषितां हरिप्रियां महामायां नमामि ब्रह्मपूजितां। सिद्धां सिद्धेश्वरीं सिद्धा विद्याधरङ्गणैर्युतां मन्त्रसिद्धिप्रदां योनि सिद्धिदां लिङ्गशोभितां। प्रणमामि महामायां दुर्गां दुर्गतिनाशिनीम् उग्रामुग्रमयीमुग्रा तारामुग्रगणैर्युतां नीलां नीलघनश्यामां नमामि नीलसुन्दरीं। श्यामाङ्गीं श्यामघटितां श्यामवर्णविभूषितां प्रणमामि जगद्धात्रीं गौरीं सर्वार्थसाधिनीं। विश्वेश्वरीं महाघोरां विकटां घोरनादिनीं आद्यामाद्य गुरोराद्या माद्यनाथ प्रपूजितां। श्रीं दुर्गां धनदामन्ना पूर्णां पद्मां सुरेश्वरीं प्रणमामि जगद्धात्रीं चन्द्रशेखरवल्लभां। त्रिपुरां सुन्दरीं बाला मबला गणभूषितां शिवदूतीं शिवाराध्यां शिवधेयां सनातनीं सुन्दरीं तारिणीं सर्वा शिवागणविभूषितां नारायणीं विष्णुपूज्यां ब्रह्मविष्णुहरप्रियां सर्वसिद्धिप्रदां नित्या मनित्यां गुणवर्जितां सगुणां निर्गुणां धिया मर्चितां सर्वसिद्धिदां विद्यां सिद्धिप्रदां विद्यां महाविद्यां महेश्वरीं महेशभक्ता माहेशीं महाकालप्रपूजितां। प्रणमामि जगद्धात्रीं शुम्भासुरविमर्दिनीं रक्तप्रियां रक्तवर्णां रक्तबीजविमर्दिनीं भैरवीं भुवनां देवीं लोलज्जिह्वां सुरेश्वरीं चतुर्भुजां दशभुजा मष्टादशभुजां शुभां त्रिपुरेशीं विश्वनाथ प्रियां विश्वेश्वरीं शिवाम् अट्टहासामट्टहासा प्रियां धूम्रविनाशिनीं कमलां छिन्नभालां च मातङ्गीं सुरसुन्दरीं षोडशीं विजयां भीमां धूमां च बगलामुखीं सर्वसिद्धिप्रदां सर्वा विद्यामन्त्रविशोधिनीं प्रणमामि जगत्तारां सारां च मन्त्रसिद्धये। इत्येवं च वरारोहे स्तोत्रं सिद्धिकरं परं पठित्वा मोक्षमाप्नोति सत्यं वै गिरिनन्दिने। कुजवारे चतुर्दश्या ममायां जीववासरे शुक्रे निशिगते स्तोत्रं पठित्वा मोक्षमाप्नुयात्। त्रिपक्षे मन्त्रसिद्धि स्यात् स्तोत्रपाठाद्दिशङ्करे। चतुर्दश्यां निशाभागे निशिभौमेष्टमी दिने निशामुखे पठे स्तोत्रं मन्त्रसिद्धिमवाप्नुयात्। केवलं स्तोत्रपाठाद्धि तन्त्रसिद्धिरनुत्तमा। जागर्ति सततं चण्डे स्तवपाठाद्भुजङ्गिने काली तारा महाविद्या षोडशी भुवनेश्वरी भैरवी छिन्नमस्ता च विद्या धूमवती तथा बगला सिद्धविद्या च मतङ्गे कमलात्मिका। एतादश महाविद्याः सिद्ध्यविद्याः प्रकीर्तिताः। श्रीमुण्डमालतन्त्रोक्तं पञ्चदश पडलान्तर्गतं दशमहाविद्यास्तोत्रं
श्रीदशमहाविद्यादेव्यार्पणमस्तु। ॐ श्रीदशमहाविद्यादेव्यै नमः।